नमामि धन्वन्तरिमादिदेवं सुरासुरैर्वन्दितपादपद्मं लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ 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 नमामि धन्वन्तरिमादिदेवं सुरासुरैर्वन्दितपादपद्मं लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ
सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् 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 सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम्
सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम्
सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरहासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशम् दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम्
सुरैर्वन्दितपादपद्मम् लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम् ॐ नमामि धन्वन्तरिमादिदेवम् सुरासुरैर्वन्दितपादपद्मम् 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 लोकैर्जरारुभयमृत्युनाशं दातारमीशं विविधौषधीनाम्